हरि ओम वेंकटेशो वासुदेव प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्री प्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवतः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरि ओम वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्री प्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवतः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरि ओम वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्री प्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे
भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्थो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येदापन्न आवतः। यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः। ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं। विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं। सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं। मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं। स्वामी पुष्करणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमुदेव न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थां साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः। गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः। वराहो वामनश्चैव नारायणादोक्षजः। श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः। श्रीनृसिंह महासिंह सूत्रागारः पुरातनः। रमानाथो महीभर्ता भूधरपुरुषोत्तमः। चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः। अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकवन्दितं। समस्तदेवकवचं सर्वदेवशिखामणि। इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा। त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे। भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्थो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येदापन्न आवतः। यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः। ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं। विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं। सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं। मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं। स्वामी पुष्करणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमुदेव न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थां साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च। जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः। गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः। वराहो वामनश्चैव नारायणादोक्षजः। श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः। श्रीनृसिंह महासिंह सूत्रागारः पुरातनः। रमानाथो महीभर्ता भूधरपुरुषोत्तमः। चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा। श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः। अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकवन्दितं। समस्तदेवकवचं सर्वदेवशिखामणि। इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा। त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे। भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्थो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येदापन्न आवतः। यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः। ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं। विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं। सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं। मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं। स्वामी पुष्करणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमुदेव न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थां साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम।
वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवतः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ओम्। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवतः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ओम्। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद् घोरे सङ्ग्रामे रिपुसङ्कटे
भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्थो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येदापन्न आपदः। यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः। ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं। विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं। सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं। मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं। स्वामी पुष्करणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमुदेव न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थां साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेयः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येदापन्न आपदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमुदेव न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थां साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः सङ्कर्षो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्णः केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेयः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगात् बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येदापन्न आपदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमुदेव न भूतो न भविष्यति। एतेन सत्यवाक्येन सर्वार्थां साधयाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम्। वेङ्कटेशो वासुदेवः प्रद्युम्नो मितविक्रमः
संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णोर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ओम्। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णोर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्म्ये वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ओम्। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः संकर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णोर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्
रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत वीतस्थो मुच्येदापन्न आपदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहमहासिंहः सूत्रागारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेयः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनोन् धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत वीतस्थो मुच्येदापन्न आपदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहमहासिंहः सूत्रागारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेयः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनोन् धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत वीतस्थो मुच्येदापन्न आपदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु। हरिः ओम।
वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति च संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ॐ। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति च संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ॐ। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेय पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन
अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत वीतस्थो मुच्येदापन्न आपदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ॐ। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहमहासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेयः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत वीतस्थो मुच्येदापन्न आपदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ॐ। वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंहमहासिंहः सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेयः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत वीतस्थो मुच्येदापन्न आपदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु। हरिः ॐ।
वेङ्कटेशो वासुदेव प्रद्युम्नो मितविक्रमः सङ्कर्षणो निरुद्धश्च शेषाद्रिपतिरेव च जनार्दनः पद्मनाभो वेङ्कटाचलवासिकः सृष्टिकर्ता जगन्नाथ माधवो भक्तवत्सलः गोविन्दो गोपतिकृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायणादोक्षजः श्रीधरः पुण्डरीकाक्ष सर्वदेवस्तुतो हरिः श्रीनृसिंह महासिंह सूत्राकारः पुरातनः रमानाथो महीभर्ता भूधरपुरुषोत्तमः चोलपुत्रिप्रियशान्तो ब्रह्मादीनां वरप्रदा श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियःपतिः अच्युतानन्दगोविन्द विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकवन्दितं समस्तदेवकवचं सर्वदेवशिखामणि इतीदं कीर्तनीयस्य विष्णुर्रमिततेजसा त्रिकालेयः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्थो मुच्यते रोगार्बुद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्थो मुच्येदापन्न आवदः यद्यदिष्ट तदं लोके तत्तत्प्राप्नोति च संशयः ऐश्वर्यं राजसन्मानं भुक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यपदं नॄणां सर्वमङ्गलकारकं मायावी परमानन्दं चत्वा वैकुण्ठमुक्तमं स्वामी पुष्करणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः वेङ्कटाचलसंस्थानं ब्रह्माण्डे नास्ति किञ्चन वेङ्कटेशसमुदेव न भूतो न भविष्यति एतेन सत्यवाक्येन सर्वार्थां साधवाम्यहम् इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिपरमात्मे वेङ्कटगिरिमाहात्म्ये वेङ्कटेशस्तोत्रं सम्पूर्णं। श्रीकृष्णार्पणमस्तु।